अथ विंशः सर्गः। ततो विनिष्टाम् ध्वजिनीम् सुग्रीवेणाभिपालिताम् ददर्श राक्षसोऽभ्येत्य शार्दूलो नाम वीर्यवान्। चारो राक्षसराजस्य रावणस्य दुरात्मनः ताम् दृष्ट्वा सर्वतोऽभ्यग्राम् प्रतिगम्य स राक्षसः। आविश्य लङ्काम् वेगेन राजानमिदमब्रवीत्, एष वै वानरक्षौर्घो लङ्काम् समभिवर्तते। अगाधश्चाप्रमेयश्च द्वितीय इव सागरः, पुत्रौ दशरथस्येमौ भ्रातरौ रामलक्ष्मणौ। उत्तमौ रूपसम्पन्नौ सीतायाः पदमागतौ एतौ सागरमासाद्य सन्निविष्टौ महाद्युते। बलम् चाकाशमावृत्य सर्वतो दशयोजनम् तत्त्वभूतम् महाराज क्षिप्रम् वेदितुमर्हसि। तव दूता महाराज क्षिप्रमर्हन्ति वेदितुम् उपप्रदानम् सान्त्वम् वा भेदो वात्र प्रयुज्यताम्। शार्दूलस्य वच श्रुत्वा रावणो राक्षसेश्वरः उवाच सहसा व्यग्रः सम्प्रधार्यार्थमात्मनः। शुकम् साधु तदारक्षो वाक्यमर्थविदाम्बरम्। सुग्रीवम् ब्रूहि गत्वाशु राजानम् वचनान् मम यथा सन्देशमक्लीबम् श्लक्ष्णया परया गिरा। त्वम् वै महाराजकुलप्रसूतो महाबलश्चर्क्षरजः सुतश्च, न कश्चनार्थस्तव नास्त्यनर्थस्तथापि मे भ्रातृसमो हरीश। अहम् यद्यहरम् भार्याम् राजपुत्रस्य धीमतः, किम् तत्र तव सुग्रीव किष्किन्धाम् प्रतिगम्यताम्। न हीयम् हरिभिर्लङ्का प्राप्तुम् शक्या कथञ्चन, देवैरपि स गन्धर्वैः किम् पुनर्नरवानरैः। स तदा राक्षसेन्द्रेण सन्दिष्टो रजनीचर शुको विहङ्गमो भूत्वा तूर्णमाप्लुत्य चाम्बरम्। स गत्वा दूरमध्वानमुपर्युपरि सागरम् संस्थितो ह्यम्बरे वाक्यम् सुग्रीवमिदमब्रवीत्। सर्वमुक्तम् यथादिष्टम् रावणेन दुरात्मना, तत्प्रापयन्तम् वचनम् तूर्णमाप्लुत्य वानराः। प्रापद्यन्त तदा क्षिप्रम् लोप्तुम् हन्तुम् च मुष्टिभिः सर्वैः प्लवङ्गमैः, प्रसवम् निगृहीतो निशाचरः। सर्वैः प्लवङ्गैः प्रसवम् निगृहीतो निशाचरः। गगनाद्भूतले चाशु प्रतिगृह्यावतारितः, वानरैः पीड्यमानस्तु शुको वचनमब्रवीत्। न धूतान् घ्नन्ति कागुस्थ वारियन्ताम् साधु वानराः, यस्तु हित्वा मतम् भर्तुः स्वमतम् सम्प्रधारयेत्।
अनुक्तवादी दूतः सन् सदूतो वदमर्हति। शुकस्य वचनं रामः श्रुत्वा तु परिदेवितम् उवाच माधवे उवाच मावधिष्ठेति घ्नतः शाखा मृगर्षभान्। स च पत्रलघुर्भूत्वा हरिभिर्दर्शिते भये अन्तरिक्षे स्थितो भूत्वा पुनर्वचनमब्रवीत्। सुग्रीवसत्त्वसम्पन्ना महाबलपराक्रम किं मया खलु वक्तव्यो रावणो लोकरावणः। स एव मुक्तः प्लवगाधिपस्तदा प्लवङ्गमानामृषभो महाबलः उवाच वाक्यं रजनीचरस्य चारं शुकं शुद्धमदीनसत्त्वः। न मेऽसि मित्रं न तथानुकम्प्यो न चोपकर्तासि न मे प्रियोऽसि हरिश्च रामस्य सहानुबन्धा स्ततोऽसि बालीव बधार्हबध्यः। निहन्म्यहं त्वां ससुतं सबन्धुं सज्ञातिवर्गं रजनीचरेश लङ्कां च सर्वां महता बलेन सर्वैः करिष्यामि समेत्य भस्म। न मोक्ष्यसे रावणराघवस्य सुरैः सहेन्द्रैरपि मूढगुप्तः अन्तर्हितः सूर्यपथं गतोऽपि तथैव पातालमनुप्रविष्टः। गिरीशपादाम्बुजसङ्गतो वा हतोऽसि रामेण सहानुजस्त्वम्। तस्य ते त्रिषु लोकेषु न पिशाचं न राक्षसं त्रातारं नानुपश्यामि न गन्धर्वं न चासुरम्। अवधीस्त्वं जरावृद्धं गृध्रराजं जटायुषं किं नु ते रामसान्निध्ये सकाशे लक्ष्मणस्य च। हृता सीता विशालाक्षी या त्वं गृह्य न बुध्यसे। महाबलं महात्मानं दुराधर्षं सुरैरपि न बुध्यसे रघुश्रेष्ठं यस्ते प्राणान् हरिष्यति। ततो ब्रवीद्बालिसुतोऽप्यङ्गदो हरिसत्तमः नायं दूतो महाराज चारकः प्रतिभाति मे। तुलितं हि बलं सर्व मनेन तव तिष्ठत गृह्यतां मागमल्लङ्कामेतद्धि मम रोचते। ततो राज्ञा समादिष्टाः समुत्पत्य बलीमुखाः जगृहुश्च वबन्धुश्च बिलपन्तमनाथवत्। शुकस्तु वानरैश्चण्डैस्तत्र तैः सम्प्रपीडितः व्याचुक्रोशमात्मानं रामं दशरथात्मजम्। लुप्येते मे बलात्पक्षौ भिद्येते मे तथाक्षिणी। यां च रात्रिं मरिष्यामि जाये रात्रिं च यामहम् एतस्मिन्नन्तरे काले यन्मया यशुभं कृतं सर्वं तदुपपद्येथ जह्यां चेद्य यदि जीवितम्। नाघातयत्तदा रामः श्रुत्वा तत्परिदेवितम् वानरानब्रवीद् रामो मुच्यतां दूत आगतः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे विंशः सर्गः।